दुर्गासप्तशत्यां तावत् अनेक व्याख्याः सन्ति। तत्र एकं तावत् भट्टनागेशेन कृतं व्याख्यानमस्ति नागेशभट्टी इति। तान् पुरस्कृत्य किञ्चित् द्वित्रिः श्लोकानि एव वक्तुम् इच्छे। तत्र उपलभ्यते संस्कृतव्याख्या वा? यद्यपि अस्मत् इत्युक्ते वैयाकरण एकवारं शृङ्गगिरौ वाक्यार्थकरणसमये महास्वामिनः सन्ति। मया वाक्यार्थः क्रियते, इतोपि स्युः। नागेशभट्टपादैः इति बहुवारं मया उक्तं वाक्यार्थः भवद्भिरवश्यकं। वस्तुतः भट्टपादैः इत्युक्तौ कुमारलभट्टपादैः तत्र प्रयोज्यते। मया तु नागेशभट्टपादैः बहुवारम् उक्तम्। प्रदर्शनाय अन्ते महास्वामिभिः उक्तं यतैः नागेशभट्टैः इति अनुक्त्वा नागेशभट्टपादैः इति बहुवारम् उक्तम्। अनेन एतेषां नागेशस्य उपरि कीदृशी भक्तिः इति ज्ञायते इति महास्वामिभिः उक्तम्। अतः नागेशभट्टः इत्युक्तौ अस्माकं किं महाभाष्यकारसदृशः सः। यः कुतः इत्युक्तौ महाभाष्यस्य अथवा महाभाष्यकारस्य हृदयं अयं ज्ञातवान् इत्युक्तौ नागेश एव उदाहरणम् इदानीन्तनकाले। कुत्रापि एतावत्पर्यन्तं कैयटोक्तविषयेषु नागेशेन अरुचिः प्रदर्शिता। कैयटोक्तविषये कैयटस्य उपरि महद्गौरवम् अस्ति तस्य, परन्तु चिन्त्यः इति बहुवारम् उक्तवान्। कैयटस्तु चिन्त्यः इति, परन्तु कैयटस्य उपरि महती भक्तिः अस्ति। इदं महाभाष्यहृदयं नास्ति इति उक्तवान् बहुवारं, भाष्यविरुद्धम्। परन्तु नागेशेन एतावत्पर्यन्तं प्रतिपादितेषु विषयेषु महाभाष्यविरुद्धम् एकमपि न दृश्यते। एतादृशी स्थितिः। अतः नागेशभट्टस्य व्याकरणशास्त्रे तादृशं महत्त्वमस्ति। पूज्यः सः। एवं च प्रथमाध्याये ब्रह्मास्तुतिः इति काचन श्लोकः वर्तन्ते। ब्रह्म चतुर्मुखब्रह्मणः स्तुतिः परमेश्वरीं पुरस्कृत्य, तत् चण्डिका परमेश्वरीं पुरस्कृत्य कृत स्तुतिः। तत्र ब्रह्मणः ब्रह्मकृता स्तुतिः, चतुर्मुखब्रह्मकृता स्तुतिः। तत्र सन्दर्भः इत्थं भवति, योगनिद्रा विष्णोः योगनिद्रायां भवति। तस्य कर्णाभ्याम् उद्भूतौ द्वौ राक्षसौ मधुकैटभौ, तौ तु ब्रह्माणं हन्तुमुद्यमौ। एवं च तत्र स्वरक्षणार्थं ब्रह्म स्तुतिं करोति चण्डिकापरमेश्वर्याः। तत्र इत्थं भवति, त्वं स्वाहा त्वं स्वधा त्वं हि वषट्कार स्वरात्मिका, सुधा त्वमक्षरे नित्या त्रिधा मात्रात्मिका स्थिता, अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः त्वमेव संध्या सावित्री त्वं देवी जननी परा इति। त्वं स्वाहा देवदान मंत्ररूप, स्वधा पितृदान मंत्ररूप, त्वं स्वाहा त्वं हि वषट्कार स्वरात्मिका, सुधा देवानामन्नं, सुधा त्वं अक्षरे। अक्षरे इत्युक्ते उपचय अपचय रहिता सर्वव्यापिनी इति। सुधा त्वमक्षरे नित्यस्वरूप। विष्णुः योगनिद्राङ्गतः तस्य कर्णाभ्यां द्वौ अस्रौ समीचीनं योगनिद्रायां स्थितः विष्णुः। तदानीं तस्य जागरणं
प्रबोधः यथा भवति तथा सत्यम् इति वा? प्रबोधनार्थाय हरे प्रबोधनार्थाय हरेः ब्रह्मा स्तौति देवीं देवी योगनिद्रां स्तौति योगनिद्रातः बहिः योगनिद्रायाः स्तुतिः न देव्याः स्तुतिः योगनिद्रातः बहिः आनेतुम् अम्बायाः एवं योगनिद्रायाम् अस्ति विष्णुः योगनिद्रायाम् अस्ति तस्य जागरणम् आवश्यकम् अन्यथा एतो राक्षसो किञ्चित् कष्टं कुर्याताम् अतः तत्र अतः अयं सन्दर्भः अतः तौ राक्षसौ अपि स्तुतिः ब्रह्मणा क्रियते स्तुतिः ब्रह्मणः क्रियते देवीं प्रति स्तुतिः क्रियते एवम् अयं तु योगनिद्रायाम् अस्ति विष्णुः योगनिद्रायाम् अस्ति तौ राक्षसौ अपि ब्रह्माणं जनितोद्यमौ इति तस्मात् स्वरक्षार्थं सृष्टि जनयितुं तावत् अम्बायाः स्तुतिं करोति ब्रह्म तस्मात् तस्य वक्तृगौरवम् इत्युक्ते अधिकमस्ति इति भवतु सुधा त्वमक्षरे नित्ये अक्षरे उपचयापचयरहिते नित्ये त्रिधा मात्रात्मिका स्थिता त्रिधा मात्रात्मिका तदुपरि श्लोकं तावत् अर्धमात्रा स्थिता नित्या या अनुच्चार्या विशेषतः त्वमेव सन्ध्या सावित्री त्वं देवी जननी परं त्रिधा मात्रात्मिका स्थिता अर्धमात्रस्थिता इत्युक्ते त्रिधा मात्रात्मिका स्थिता इत्युक्ते ह्रस्वदीर्घप्लुतरूपा वा अर्धमात्रा इत्युक्ते व्यञ्जनरूपा वा इति एकमर्थम् उक्त्वा त्रिधा मात्रात्मिका स्थिता इत्युक्ते अकार उकार मकार रूपा अर्धमात्रा इत्युक्ते तदुपरि बिन्दुरोदिन्यादिमात्ररूपा वा इति एकम् अर्थम् उक्त्वा त्रिधा मात्रात्मिका स्थिता इत्युक्ते जाग्रत् स्वप्न सुषुप्तिरूपा अर्धमात्रा इत्युक्ते तदुपरि तुरीयरूपा इत्यपि अर्थं कृतं अर्धमात्रा त्वमेव सन्ध्या सावित्री त्वं देवी जननी परा त्वयेतद् धार्यते विश्वं त्वयेतद् सृज्यते जगत् त्वयेतद् पाल्यते वे त्वमत्स्यन्ते सर्वदा इति ब्रह्मलिङ्गमिव अभाति परन्तु उत्तरे श्लोके तावत् ब्रह्मलिङ्गं सृष्टु भवति अत्र अत्स्यन्ते सर्वदा इति अत्सि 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 अन्ते सर्वदा इति विग्रहः अत्सि अस्ति न अत्स्यन्ते अत्सि किम् अस्ति न मध्यपुरुषे एकवचनं अत्सि तकार सकारे अत्सि अत्सि तत्र अत्सि इत्युक्ते आत्मसाक्षात्कारं करोषि आत्मसाक्षात्कारं करोषि इति अर्थः कृतः एवं प्रलयं करोति इत्यर्थः तदेव तत्र उत्तरश्लोके उत्तरश्लोके तद् विशिष्टौ सृष्टिरूपात्वं सृष्टिरूपात्पालने तथा संहृतिरूपान्ते जगदोऽस्य जगन्मये इत्युक्तं तत्र ब्रह्मलिङ्गं स्पष्टमेव अस्ति तस्मात् अत्रापि ब्रह्मलिङ्गं मास्तु इति अत्सि इत्यर्थिके आत्मसाक्षात्कारं करोषि इति उक्तं तस्मात् तिरोधान अनुग्रह रूपा चण्डिका परमेश्वरी इति अर्थः लभ्यते तत्र तन्त्रशास्त्रे जगदुत्पत्ति अनुग्रहम् अनुग्रह रूप अत्सि इत्युक्ते आत्मसाक्षात्कारं करोषि इति अत्सि इत्यनेन आत्मसाक्षात्कारं करोषि इत्यर्थः कथं लभ्यते इत्येव संशयः त्वमत्स्यन्ते इति अस्ति तत्र त्वमत्स्यन्ते इति त्वम् अत्सि अन्ते इति पदच्छेदः पक्षयिष्यति उक्तौ नाशयिष्यसि इत्यर्थे प्रयुक्तं प्रलयमपि त्वमेव करोषि इत्यर्थे
सत्यं परन्तु आचार्य अग्रे अग्रिमश्लोके अयमेव अर्थः अन्येन पदेन उच्यते अतः अस्य पदस्य अर्थान्तरं किञ्चित् समीचीनं तदुक्तं ब्रह्मसाक्षात्कारम् इति अर्थः कथं लभ्यते अधपक्षणे इति तावत् कथं लभ्यते इति चिन्तनीयम् इति अविद्या इतः प्राक् हनहिंसागत्योः इति अस्ति गत्यर्थकः भवति कथञ्चित् सङ्गमनं कृतम् अस्माभिः पूर्वं किञ्चित् तत्र किं द्विमात्रा इति तत्र त्रयः अर्थाः निरूपिताः तत्रापि अयं संशयः मम उत्पन्नः अक्षरात्मिका इति उक्तेपि तन् मात्राशब्दः तं बोधयति ओङ्कारं यदा उच्यते तदानीं तद् बोधयति परन्तु जाग्रत्स्वप्नसुषुप्त्यवस्थां यदा बोधयति तदानीं मात्राशब्दः कथं तत्र उपयुक्तः इति प्रश्नः भवति तत्र एवं तदेव परन्तु मात्राशब्दः तत्र कथम् उपयुक्तः तत्र माण्डूक्योपनिषत् उक्तरीत्या अकार उकार मकारात्मकः जाग्रत् तत्र इदानीं मात्रात्रयम् अस्ति किल मात्राशब्दः कालपरः साक्षात् मात्राशब्दः तादृश अवस्थां न बोधयति भोः पूर्वं द्वितीयः यः अर्थः उक्तः अकार उकार मकार इति तमादाय उपनिषत्सारमादाय च तृतीयः अर्थः वदनीयः इति उक्तः। तदा इदानीं तत्र कालवाचकः मात्राशब्दः एवं खलु अवस्थावाचको नास्ति किल अवस्थायां जाग्रत् कालः भोः जाग्रत्कालः कालत्रयबोधकः तुरीयावस्था इत्युक्तौ सोऽपि काल अवस्था इत्युक्तौ अवस्थात्मकः कालः अतः मात्राशब्दः कालवाचकः अस्माकं व्याकरणशास्त्रे अस्ति किल मात्राशब्दः एकमात्रा कालः इति वस्तुतः मात्राशब्दः कालपर्याये एव ऊकालो अच्रस्व दीर्घप्लुत ऊकालो अच्रस्व दीर्घप्लुत अस्ति किल अतः क्लेशः नास्ति तस्मिन्नपि व्याख्याने क्लेशः नास्ति समीचीनं समीचीनं तत्र किमस्ति अत्ताचराचरग्रहणादि तत्र अत्ता इत्युक्तौ मोक्षयिता इत्येव अर्थः तथा नास्ति अत्र अन्यः अर्थः प्रतिपादितः ब्रह्मसाक्षात्कारपरत्वेन अर्थः उक्तः अस्सि पदेन ब्रह्मसाक्षात्कारः उक्तः तत्रापि कठोपनिषद्यपि भवतः बोधनः इत्यत्रापि सत्यं तत्र सर्वनाशकारणम् इत्युक्तं ब्रह्म अत्र तदा नास्ति सर्वनाश साक्षात्कारः भोः प्रत्यक्षम् अपरोक्षम् अपरोक्षज्ञानम् इत्युक्ते अनन्तरे श्लोके विसृष्टौ सृष्टिरूपात्वं स्थितिरूपा च पालने इत्युक्तं तत्र ब्रह्मलिङ्गं पूर्णमेव अस्ति कृत्वा प्रकृतश्लोके अस्ति इत्युक्ते अविद्या नाशयति माया नाशयति ब्रह्मसाक्षात्कारं करोषि इति अर्थः इदानीं सम्यक् अस्ति अविद्यां नाशयति इत्युक्तौ नाशयति इत्यर्थः अविद्यां नाशयति अविद्यानाशे किं भवति साक्षात्कारः एव किल इदानीं रज्जौ सर्पभ्रान्तिः जाता नाम इदानीं किमस्ति रज्ज्वज्ञानम् अस्ति रज्ज्वज्ञाननाशे रज्जुसाक्षात्कारः भवति एवमेव ब्रह्मणि प्रपञ्चभ्रान्तिः जाता ब्रह्माज्ञानम् अस्ति ब्रह्माज्ञाननाशे ब्रह्म यथा रज्जुः प्रत्यक्षः एवमेव ब्रह्म प्रत्यक्षं भवति अतः साक्षात्कारः ब्रह्मसाक्षात् इदानीं पूर्वं न पठितं भवद्भिः अविद्यां नाशयति साक्षात् ब्रह्मसाक्षात्कारः इत्युक्तम् एतैः अत्सीत्पदेन ब्रह्मसाक्षात्कारः कथम् इति प्रश्नः आगतः अत्रैव बहु विचारः अस्माभिः अत्र कृतः विचारस्य इदमेव फलं बहु फलं जातम् इदानीं ब्रह्मसाक्षात्कारः त्वमस्यन्ते इत्यनेन अयमर्थः कथं लभ्यते मार्कण्डेयपुराणे कथं लभ्यते इति अविद्यानाशः अविद्यां भक्षयति इत्युक्तौ नाशयति च बहु समीचीनमस्ति बहु सम्यक् नूतनः विषयः भवद्भिः यतः त्वमस्यन्ते इत्यत्र अयमर्थः लभ्यते इति एतावत्पर्यन्तं न ज्ञातं बहु समीचीनम् इत्युक्त्वा एवं वा श्लोकान्यत् सन्ति बहु समीचीनमस्ति बहु
समीचीनः विषयः एभिः मार्कण्डेयपुराणे विषयः प्रतिपादितः। पश्यन्तु, मया विशिष्टं